त्रिपुरा परमाशक्तिराद्या जातादिताः प्रिये स्थूल सूक्ष्म विभेदेन त्रैलोक्योत्पत्ति मात्रिका त्रिकैकं कृत्वा ऋजुविमर्शिनीकारः आदौ त्रिपुरा पदं व्याख्यायति त्रिपुरा पदं निरूपयति परमा परम पारम्यं सर्वोत्कृष्टत्वं शक्ति सर्वधारिका माया लक्षणया विमोहिनी त्रिपुरा परमाशक्ति आद्या जाता दितः प्रिये तत्र विमोहिनी व्यामोहकत्वं तत्र ये केवलं ब्रह्मादीनां स्वस्व व्यापारे जगत् उत्पत्ति स्थिति लय तिरोधान अनुग्रह इत्यादौ नियोजकत्वम् एव अत्र व्यामोहकत्वं माया लक्षणया विमोहिनी आद्या प्रथमोन्वेष रूपा स्वेच्छाया प्रथमा त्रुटिः इति स्वातन्त्र्यशक्तिरेव संपूर्णं सृष्टिजातं व्याप्नोति अत एव आद्या त्रिपुरा परमाशक्तिः आद्या आद्या जाता तत्र आद्या जाता व्यक्तिं गता ज्ञानेच्छा क्रिया चित्परा इत्यादि रूपेण पंचधा विभक्ता यद्वा वामा ज्येष्ठा अंबिका रौद्री इति रूपेण बहुविधं बहु भेद विभागमापन्ना भवति जाता व्यक्तिं गता तत्र चंड्यामपि वर्तते दिवाकरजी नित्या पिशाचगणमूर्ति नारायण देवानां कार्यं उत्पन्नेति तदा लोका सा नित्याप्यभिधीयते जी उत्पन्ना तत्र उत्पन्ना षड्भाव विकारांतर्गत उत्पत्ति स्थिति इत्यादि नाम तत्र प्रसंगः नास्ति यतो हि आद्या इत्यादि भी पूर्वमेव शिंशिता जाता व्यक्तिं गता आदितः महाप्रकाश स्वरूप अनुत्तर शिवात्मनः महाप्रकाश रूप अनुत्तर शिवात्मनः स्वरूपभूता विमर्श शक्ति अत्र स्वरूपभूता इति अविनाभावभूता महाप्रकाशस्य तत्र केवलं स्वप्रकाशात्मकत्वम् एव तावद् वर्तते महाप्रकाश रूप अनुत्तर शिवात्मनः शिवरूपभूता विमर्श शक्तिः विमर्श शक्ति ही बीजोच्छून्यात बीजोच्छून्याजातुच्छुना उच्छुना तत्र भवति शृंगाटकवत् बिंदुः नादः बिंदुरूपेण घनीभावं प्राप्तः बिंदुश्च शृंगाटकाकारं भवति एकः बिंदुः त्रिकोणम् आपन्नः ज्ञानेच्छा क्रिया इति त्रिकोणभावं प्राप्तः उच्छूनतां प्राप्नोति उच्छूनताम् आश्यानतां प्राप्नोति तो तत्र भवति वामज्येष्ठा रौद्री अंबिकादिरूपेण शृंगाटकाकारः बिन्दुः जायते अत एव प्रोक्तं विमर्शशक्ति महास्फुरत्तात्मा अनुभवैकगम्या तर्हि एव शृंगाटकाकारः त्रिकोणाकारः तत् सर्वं केवलं बुद्धौ अवताराय एव प्रपञ्चते वस्तुतस्तु स्वाभ्यंतरे गुरुणा विहित शक्तिपात द्वारा व्युत्थित कुंडलिनी नादश्रवण नादानुसंधानादि विधौ सा स्वानुभवैकगम्या भवति महास्फुरत्तात्मा अनुभवैकगम्या स्पंदशक्तिः उज्जृंभिता इत्यर्थः इत्येव जाता आदितः इति अनयोः पदयोः अर्थः क्रियते स्थूल सूक्ष्म विभेदेन त्रैलोक्य उत्पत्ति मात्रका अत्र विमर्शनीकारः स्थूल विभेदं स्थूलं भवति कला तत्व भुवना विधेय रूपार्थ त्रिकम कला तत्व भुवन और मंत्र अर्थात अविधेय रूपार्थ त्रिकम अर्थात प्रकाशाद्वः स्थूलं सूक्ष्मं भवति वर्णपद क्रमः मंत्र अभिधान रूप शब्द त्रिकम अर्थात विमर्शार्था भवति सूक्ष्म और प्रकाशार्था भवति स्थूल तयोर्विभेदेन सा एव एका शब्दार्थयो यथा शब्दार्थयोः ईषद पार्थक्यादि दशासु विमर्शध्वपरा
और प्रकाशात्परा एका एव शक्तिः जायते इत्येव तयोर्विभेदेन इत्यस्य अर्थः। तत्तद्रूपेण स्वात्मानं बिभरति। अथवा स्थूलं कार्यम् अत्र वैकल्पिकेन अर्थः स्थूलं नाम पृथिव्यापस्तेजो वायुर्नभ इति कार्याणि। सूक्ष्मं शब्दस्पर्शरूपरसगन्धादयः एतेषां पञ्चमहाभूतानां गुणाः। तो कार्यं भवति स्थूलरूपा अन्यत्र तर्कसङ्ग्रहादौ वर्तते सा द्विधा स्थूला कार्यरूपा कारणरूपाश्च। तो तत्र वैकल्पिकेन वैशेषिकशास्त्रोक्तम् अपि शास्त्रोक्तम् अपि यत्र समर्थितं। त्रैलोक्योत्पत्तिमातृका कर्तृकरणकर्मव्युत्पत्त्या लोक लोकन लोक्यात्मा। अत्र लोक लोचिरी इत्यस्य दर्शने अर्थे प्रकाशे अर्थे अत्र ग्रहणं भवति। कर्तृकरणकर्मव्युत्पत्त्या लोक लोकन लोक्यात्मा प्रपञ्चः षट्त्रिंशत् तत्त्वसमुदायः। लोक इत्यनेन यत् भूरादिलोकः भूरिति वा असौ लोकः भू इत्यन्तरिक्षं स्व इति आदित्यः तद्वत् लोक इत्यस्य भूरादिलोकानां ग्रहणम् आगमशास्त्रेण क्रियते। शाङ्करद्वैते विन क्रियते। शाङ्करमते भूरिति सन्मात्रा भुव इति चित् स्वः इति सु वरेण्यत्वात् सुखरूपः। एवमेव अस्य सम्प्रदायसिद्धः अर्थः भवति लोकः प्रकाशः आलोकः। आपूर्वकं लोक इति धातोः आलोक इति अर्थः भवति। तन्त्रालोके एवमेव अर्थः स्वीकृतः। त्रैलोक्योत्पत्तिमातृका कर्तृकरणकर्मव्युत्पत्त्या लोकलोकनलोक्यात्मा प्रपञ्चः षट्त्रिंशत् तत्त्वसमुदायः। अत एव त्रिलोक एव त्रैलोक्यम्। अर्थात त्रिप्रकारं लोकन लोक्य लोकः लोकन लोक्यात्मा प्रकाशः प्रकाशनम और प्रकाश्य। प्रपंचे ये त्रिधा प्रकाशनः प्रकाशः और प्रकाश्यः एवं त्रिप्रकारः भेदः परिकल्प्य भवति त्रीणि त्रयोलोकाः। षट्त्रिंशत् तत्त्वसमुदायः त्रिलोक एव त्रैलोक्यं। तस्योत्पत्तौ समुदये मातृभूता कारणभूता। मातृशब्देन अपि यत्र कारण एव स्वीकृतं ऋजुविमर्शिनीकारेण। इदानीम् अस्य अर्धरत्नावलीम् अवलोकयिष्यामः। परमाशक्तिरिति समानाधिकरण्यात् बीजापूर्ववद् अकारात्मनः शिवात् कारणात् तथैकरसविमर्शात्मक हकारपर्याय कामकलारूपेण या जाता परिणता सा भवति परमाशक्तिः। बीजापूरवत् अकारात्मनः शिवात् या जाता। बीजापुरे यथा बीजापुर इत्यस्मिन् पुनः तस्य बीजानां बीजेभ्यः तस्मिन् निगृहीतानि सन्ति सम्पूर्णं सृष्टि बीजापुर इत्यस्मिन्। तो तद्वद् अकारात्मनः शिवात् कारणात् यत् समुद्भूतं तस्य नाम भवति परमाशक्ति। अयं भावः वामादिचतुष्कला संपिंडित रूपाद अकारांकुर रूपेण इत्यादि। वामादिचतुष्कला संपिंडित रूप एक एव शक्तिः वामा ज्येष्ठा रौद्री अंबिका इति चतुर्धा परिणता। चतुर्धा विभक्ताः सन् संपिंडित रूपः अथापि संपिंडित रूप। यथा बीजापुर भवति ये हिमाचल प्रदेशे गगल इति नामधेयः भवति। बीजापुर एक नींबू तस्य जंबीरः भवति आकरः। तो तद्वत् तस्मिन् बीजानां यथा सन्निवेशः भवति तथैव यस्यां परादि चतुष्कलानां वामादि चतुष्कलानां वामा ज्येष्ठा रौद्री अंबिकानां संपिंडित रूपत्वात् ऐक्यलौल्यं तत्र भवति। संपिंडित रूपत्वात् अकारांकुर रूपेण इति अर्थः। परमाशक्ति चतुष्कला समष्टि रूपिणी केवल हकारात्मकी शक्ति
प्रकाशाद उल्लसन्ति या जाता इति यावत्। तो या परमा शक्ति ही अकार रूप प्रकाशात हकारात्मिका शक्ति या जाता अर्थात उभयोः सामरस्य रूप अहमर्थ पर्यवसेय अहमर्थस्य प्रत्यभिज्ञापकत्वात् भवति। जाता जाता समुत्पन्ना अत्र व्यक्तिं गता। जाता इत्यस्य अर्धरत्नावलीकारः विशुद्धशैवागमरीत्या एव अस्य ग्रन्थस्य अर्थं अस्य व्याख्यानं करोति। हकार जातादितः प्रिये इति अभिव्यक्तात् हकारात्मकात् शिवात् समुत्पन्ना। कोऽपि प्रायः इच्छादि चतुष्कला मंत्राविधान रूप शब्द त्रिकम इच्छादि ज्ञान इच्छा क्रिया और चित यद्वा ज्ञान इच्छा क्रिया और स्वातंत्र शक्ति येषां चतुर्णाम मंत्राविधान रूप शब्द त्रिकम तयोर्विभेदेन जाता अभिव्यक्त अथवा वैकल्पिको अर्थः स्थूलम कार्यम पृथिव्या तेजो वायु आकाश सूक्ष्मं येषामेव रूपम रसो गंध रूपम शब्दः स्पर्शः शब्द इति भवति सूक्ष्म। तो स्थूल सूक्ष्म विभागेन इत्यस्य उभयतः अस्य व्याख्या क्रियते। इदानीं त्रैलोक्योत्पत्ति मातृका इत्यस्य को अर्थः कर्तरि करण कर्म व्युत्पत्त्या लोकलोकन लोक्यात्मा इति तु आसीत् अर्धरत्नावलीकारस्य मतो। अत्र लोक्यते अनेन इति लोकः त्रैलोक्यम्। तो लोक्यते अनेन इति त्रैलोक्यम् अनेन अर्थरत्नावलीकारेण लोक इत्यस्य लोक्यते लोचनम् अपि अर्थः कृतं लोकनम् और त्रैलोक्यम् लोकः अनेन लोक्यते। लोकानाम् एतत्र अस्माकं मङ्गलाचरणे पर्यवसाने अपि उच्यते ओम नमोऽहं पदार्थाय लोकानां सिद्धि हेतवे। सुप्रकाशात्मनः शिवे सिद्ध्यन्ति लोकाः। तो अत्र लोक्यते अनेन इति लोकः त्रैलोक्यम्। धाम तृतीयस्य उत्पत्ति स्थिति मातृका चक्र इति तथा उच्यते। अत्र लोक इति पदेन त्रैलोक्य संबंधात् यत् त्रैलोकानां त्रयी हुतुजां मात्रा त्रयी त्रिस्वरम् इत्यादि श्लोके यत् त्रिकं वर्तते तत्सर्वं त्रैलोक्य इति पदेन अपि उह्यते। एवं सप्तषष्टिवर्णरूपिणी त्रिधाम जननी जाता इति संबंध। लोकानां धाम इत्यनेन अपि संबंध। तत्र प्रमात्र प्रमाण प्रमेय धामः तत्र उपरि यत् प्रोक्तं स्थूल सूक्ष्म कारण इत्यादि ध्यानं यद्वा शब्द परा पश्यन्ति मध्यमा इति रूपं ध्यानं धाम त्रिधाम इति पदेन जागृत स्वप्न सुषुप्त्यात्मकं धाम धात एषां त्रिधामानां जननी जाता समुत्पन्ना आविर्भूता। अथवा रसस्यादाये तत्र किं वर्तते पुरा सुता दक्षस्यादौ एकादिव ये एक श्लोकः वर्तते मार्मिकः। अद्रितनया सुतस्य दक्षस्य सुता अद्रितनया एवं एका सती भगवती परमार्थतोपि सन्दृश्यसे बहुविधा नर्तकीव। तो तत्र केवलं तत्तद् रूपस्य आसादनम् एव अत्र जाता इति पदेन निर्दिष्टा। एवं त्रिबीजात्मक प्रकाशः एव त्रैलोक्यम् इत्यर्थः। त्रिबीजात्मकं प्रकाशः वैखरी रूपं वाग्भवबीजं तद्भवति आग्नेयं मध्यमा रूपं कामराजं भवति सूर्यात्मकं सूर्य सौरतेजः पश्यन्ति रूपं शक्तिमीयं भवति चन्द्रं तेजम्। अनेन शरीराभ्यन्तरे भङ्क्त्या त्रैलोक्य त्रिबीजात्मकः प्रकाशः त्रैलोक्यम् तस्य उत्पत्तिकारिणी मातृका।
अनेन शरीराभ्यन्तरे भङ्ग्या उपासना प्रकारोऽपि दर्शितः। मूलम् आरभ्य नाभिपर्यन्तं प्रथमकूटः वह्निखण्डः वह्निबीजं, मतलब नाभिम् आरभ्य और ललाट पर्यन्तं सौरबीजं, ललाटम् आरभ्य सहस्रार पर्यन्तं चंद्रखण्डः और तृतीय बीजं, तृतीय कूटम्। अत्र लोकशब्दः आलोकपर्यायः प्रकाशपर्याय इत्यर्थः। अकार हकारयोः चतुष्कलाश्रय आश्रय अवयवात् व्यष्ट्या सामरस्ये तत्त्रिविध प्रकार प्रकाशपर्यालोकवत् पश्यन्ती रूपतया परम् इति सिद्धवत् कृत्वा पुनर्मध्यमा वैखर्योः स्थूलसूक्ष्मभावात् परसूक्ष्म पररूपः स्थूल सूक्ष्मरूपः स्थूलरूपः इति त्रिप्रकारः भेदः प्राप्यते। शिवशक्तिलोकनम, शिवशक्ति अभिन्नम, तथा च अव्यक्त एकादशाक्षरानंत अनंतर समयम पश्यन्ति वाग्रूपम नवनादात्मकम स्थूल सूक्ष्म वर्ण मध्यमा वाग्रूपम सप्तचत्वारिंशद व्यक्तिलिपि विप्रकीर्णम वैखरी वाग्रूपम इति त्रिधा लोकनम इत्येवं त्रयस्त्रिलोक त्रिप्रकारः तेषां समुदायः त्रैलोक्यम्। एकवारं पुनः अवलोक्यते। अकार हकारयो आलोक आलोक पर्यायः लोकशब्दः। तत्र लोके आङ् इति आसमन्तात् प्रकाश्यते, प्रकाशः प्रकाशयति इति प्रकाशः। अकार हकारयोः चतुष्कलाश्रय अवयवत्वात्, चतुर्णां कलानाम् अर्थात पश्यन्ति इत्यादि चतुर्वाचाम् आश्रय आश्रय अवयवत्वात्। यतो हि सर्वम् अकार हकार इति अंतर्वर्ती संपूर्णं मातृका चक्रम मातृका जातम अहमरतः चतुर्धा विभक्तः। तत्र वैखरी मध्यमा वैखर्योः स्थूल सूक्ष्म भावः, परस्थूल सूक्ष्म स्थूल स्थूल भावः एवं त्रिधा भेदः। त्रिविध प्रकाश पश्यन्ति रूप सूक्ष्मतया परम् इति। पश्यन्ति रूप सूक्ष्मतया परम सिद्धवत कृत्वा पुनर्मध्यमा वैखर्योः स्थूल सूक्ष्म भाव अर्थात सूक्ष्म मध्यमा वैखरी स्थूल परस्थूल परसूक्ष्म स्थूलाकारं त्रिधा भिन्नं शिवशक्तिलोकनं। शिवशक्ति शिवयोः त्रिप्रकार भेदस्य अवलोकनं यथा भवति तस्य नाम आलोकः। तो त्रैलोक्यम् अत्र एवं व्याख्यातं। शिवशक्त्यभिन्नं तथा च अव्यक्त एकादशाक्षर अनन्तर समयम्। अव्यक्त एकादशमः भवति एकारः, प्रथमकूटः, वाग्भवकूटः। पश्यन्ति वाग्रूपं नवनादात्मकः, तत्र नाद एव नाथः। नवनादः नवनाथः, तत्र नादात्मनः नादप्रतीकः यद्भवति नवनादः। यद्वा नवनादाः हकारम् आरभ्य षकारपर्यम् उन्मनी समनी बिंदुआकाशम् आरभ्य इंदुआकाशम् आरभ्य समन्याकाश पर्यन्तेषु संसर्पन् नादः भवति नवात्मकः। पश्यन्ति वाग्रूप नवनादात्मक स्थूल सूक्ष्म वर्ण मध्यमा वाग्रूपम सप्तचत्वारिंशत् व्यक्तिलिपि विप्रकीर्णम्। सप्तचत्वारिंशत् व्यक्तिलिपिः यत् लेखनादौ यत् भवति यद्वा सप्तचत्वारिंशत् वर्ण लिप्यक्षरादि लिपिरूपेण विप्रकीर्णं विस्तीर्णं वैखरी वाग्रूपम्। सप्तचत्वारिंशत् तदनन्तरं भवति पश्यन्ति नवनादात्मकः और शिवशक्ति इत्यादि भवति एकादश स्वर। यद्वा एकादशाक्षरानन्तरम् अनन्तरसमयो वाद्यभोविनागतः। त्रिधा लोकनम् इत्येव त्रयस्त्रिलोक
त्रिप्रकारः तेषां समुदायः त्रैलोक्यम्। तो त्रिप्रकारं यस्य प्रकाशः यद्वा त्रिधा त्रिप्रकारेण प्रकाशति प्रकाश्यते इत्येव त्रयः त्रिलोक त्रिप्रकाराः तेषां त्रिप्रकाराणाम् आलोकानां समुदायः त्रैलोक्यं। तत्त्रिप्रकाराः अग्नि सूर्य चंद्र इति पुरा व्याख्यातम्। मातृकाकारणभूता शिवशक्तिरित्यर्थः। त्रिवृत्करणवृन्दं वृन्दं वृन्दमेव इदमपि ज्ञातव्यम्। अत्र त्रिवृत्करणप्रक्रिया वर्तते तद्वतिहा अपि तच्च इदमपि ज्ञातम्। अत्रापि त्रिवृत्करणम् अर्थात् मातृका शिवशक्तिः कारणभूता तदनन्तरं त्रैलोक्यम्। आदौ शिवशक्तिरूप कारणभूता मातृका तदनन्तरं त्रैलोक्यम् इत्यपि अस्य त्रिवृत्करणम् अनया रीत्यापि त्रिवृत्करणं भवति। अन्यच्च रसाधारबीजं पश्यन्ति रूपं च इत्यपि शरीरान्तरवर्णचक्रं त्रिबीजवत् प्रकाशवत् स्यात्। रसाधारबीजं पश्यन्ति रूपं रसाधारबीजं षड्प्रकारं बीजं पश्यन्ति रूपं च इत्यपि शरीरान्तरवर्णचक्रं रसाधार षडाधारेषु त्रिबीजवत् प्रकाशवत् स्यात्। एवं वर्णक्रमस्य शरीरान्तर उपासना प्रकारोपि वर्णितः इति अर्धरत्नावलीकारः। अच्छा, पंचमे शिवमुनि अद्य ये भवि भट्ट नागत शिवमुनि वर्तते गतः वा? अस्मि स्वामीचरण अस्मि स्वामीचरण ये भवि भट्ट नागत जी स्वामीचरण लिङ्गः तु प्रेषितं ग्रन्थः वर्तते भवतां परुदौ अस्ति स्वामीचरण ग्रन्थः प्रपञ्चसा पञ्चनवतितमः शताधिकपञ्चनवतितमः पृष्ठः नै अस्य नित्याषोडशकारणस्य। जी स्वामीचरण तो तुमको चिलीज कितना का बताऊं कवलीकृतनिश्चेष रामस्वरूपिणो अस्यां परिणतायां तु न कश्चित् पर इष्यते। अशेष निशेष तत्वग्राम स्वरूपः कवलीकृतं यया तस्याः परतरम् अपरः किमपि न इष्यते। स्वामीचरण पृष्ठसङ्ख्या किमस्ति? 95 पंचनवति शताधिक पंचनवति शताधिक पंचन अस्यां परिणतायां तु न कश्चित् पर इष्यते। अस्याः पूर्वोक्तमः त्रिपुरसुन्दर्याः परिणतायां किमपि परं न इष्यते। कवलीकृत इति कवलीकृतो ग्रासीकृतः निरवशेषो निरवशेषः निःशेषः निरवशेषः। कवलीकारः भवति क्रमचतुष्टये प्रथम उद्योगावभास चर्वण अलङ्ग्रासः। तत्र साधकेभ्यः अपि यथा अलङ्ग्रासः भवति अलङ्ग्रासे सम्पूर्णं यत्किमपि इदमंशः विद्यते चैत्यजातं वर्तते तत्सर्वम् अहमि प्रविलाप्यते कवली क्रियते। यथा भोजनं मातृसात् क्रियते कवलं मुखे न्यस्य आत्मसात् भवति एवमेव यया सम्पूर्णं तत्त्वग्रामः निःशेषतत्त्वग्रामः षट्त्रिंशत् तत्त्वात्मकः तत्त्वग्रामः कवलीकृतं तस्य अस्यां तादृश्याः भगवत्याः परिणतायां तु कश्चित् परः न इष्यते। तस्याः सर्वं अत्रैव सर्वरूपमयी देवी सर्वं देवीमयं जगत् अनया रीत्या सिद्ध्यति। मुचेत् घटपटगुञ्जापुञ्जादिषु व्याप्त्यनुसन्धानस्य तु निस्तरः एव नास्ति। तानि च शिवशक्ति सदाशिवेश्वर शुद्धविद्या माया कला विद्याराकारणीयति पुरुषपुत्री मनोवृत्ति अहंकार शोक तत्चक्रिवा घ्राण वाक्वाणिपादुपस्तु वायुः
शब्दस्पर्शरूपलसत्तुं आकाशवायुवह्नि सलिल भूमयः अयम् अर्थः बीजावस्थायाम् अंकुर कांडपत्र पुष्पफलादिवच्छक्यवस्थायां मन्तः सदात्मना वर्तते कार्यरूपः प्रपञ्च इति। अस्यामिति अस्यां विमर्शाख्यायां शक्तौ परिणतायां विकासभावमापन्नायां परो विमर्शपदवी व्यतिरिक्तो विमृष्टरूपः अयं भावः विमर्शाख्यायाम् अस्यां शक्तौ षडध्वस्फारमय षट्त्रिंशत् तत्त्वगर्भं गर्भमहाहंता परामर्श महाविभूतिरूप प्रपंचात्मना महाविकास भावं मापन्नायाम् एतत् स्थिति व्यतिरिक्तः कश्चिदस्ति इति वादोऽयम् अनुपपन्न इति। अयम् अर्थस्तु नाद्योत्यते। अच्छा, वादः कम् अनुपपन्नः? वादः किमासीत्? कार्यकारणभावः। वादः अत्र कार्यकारणभावः। बीजावस्थायाम् अंकुरकाण्डपत्रपुष्पफलादिवत् शक्त्यावस्थाम् अन्तः सदात्मना वर्तते कार्यरूपः प्रपञ्चः। तत्र प्रपञ्चस्य सदैव स्थितिः मन्यते आगमेषु। यथा तेषां के मीमांसकानां न कदाचित् अनीदृशं जगत् इति मतं वर्तते, तद्वत् यहापि विद्यमानस्य प्रपञ्चस्य सदैव विद्यमानता वर्तते। अस्यां विमर्शाख्यायां शक्तौ परिणतायां विकासभावमापन्नायाः। अत्र परिणामः विकासभावं, परिणामः विकासभावम् आपन्नः। परो विमर्शाग्नि व्यतिरिक्तो अविमृष्टरूपः। विमर्शाख्यायाम् अस्यां शक्तौ षडत्वस्पारमय षट्त्रिंशत्तत्त्वगर्भं महाहंता परामर्श महाविभूतिरूप प्रपंचात्मना महाविकासभावमापन्नायाम् एतत् स्थितिव्यतिरिक्तः कश्चिदस्ति। एतत् स्थिति व्यतिरिक्त अर्थात संपूर्णं विश्वप्रपंचं यस्यां निगृहीतं यस्मात् निर्गतं विनिर्गतं यस्मिन् यश्च प्रपंचं व्याप्नोति यश्च प्रपंचशेषी अर्थात प्रपंच व्यतिरेकी तस्याः व्यतिरिक्तम् अन्यत् किमपि नास्ति इति वादः एव समीचीनं। तस्य व्यतिरिक्तः अन्यत् कश्चित् वर्तते इति वादः उपपन्नं नास्ति, न समीचीनं। स्पष्टम्? जी स्वामीचरणः। स्वामीचरणः तत् न कदाचित् अनीदृशं जगत् यः सिद्धान्तः वर्तते मीमांसकानां तस्य स्वामीचरणः संगतिः यथा पूर्वम् अकल्पयत् इत्यादि वाक्ये तत्र भवति अत्र समानता वर्तते। यतो एतेषां मते प्रपञ्चस्यपि सात् वर्तमानस्यैव विद्यमानस्यैव प्रपञ्चस्य पुरा अवस्तुभूतस्य प्रपञ्चस्य मायिकात् परिणामं यद्वा विवर्त इत्यादि रूपेण प्रपञ्चस्य सृष्टिः अत्र न भवति। विद्यमानस्य भगवत्याः शक्तौ विद्यमानस्य एव प्रपञ्चस्य किं भवति, सृष्टिर्भवति। तत् उदाहरणं वर्तते। प्रसेवकादौ न्यस्त कस्यचित् प्रसेवके अक्षोटफलं वर्तते। विद्यमान एव अक्षोटफलः यथा निर्गत्य पाण्यादौ अभिव्यञ्जते, तत्र मायिकम् अक्षोटफलं तत्र न भवति। यदा वेदान्तीनाम् अन्येषां वा मतं वर्तते। आगमिकानां मते परमेश्वरसङ्कल्प अप्रतिहतसङ्कल्पत्वात् परमेश्वरस्य षट्त्रिंशत्तत्त्वात्मकी पारमेश्वरी सृष्टिः मिथ्या न भवति और तस्यापि परमेश्वरवद् नित्यत्वं स्वीक्रियते। भूयस्यात् प्रतिमीलनम् एवं भवति। ये अस्माभिः पठ्यते ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभाषिणे। तो तत्र नमः शिवाय सततं पंचकृत्यविधायिने सातत्यम् इति पदस्य सततम् इति पदस्य पंचकृत्येन अपि अन्वयः श्रेष्ठतरः भवति। पंचकृत्यानां सातत्यं भवति। उत्पत्ति स्थिति लय तिरोधान अनुग्रह ये चक्रवर्त एतेषां
सातत्यं पौर्वापर्यं निरन्तरं नैरन्तर्यं भवति अनवरतत्वम् अनवरतं चलति। तो एवं सति षट्त्रिंशत् तत्त्वव्यतिरिक्तं यद्वा षट्त्रिंशत् तत्त्वगर्भे यत् गर्भमहाहन्ता परामर्शः अत्र एवम् अस्य समासः भवति। महाहन्ता परामर्शः यस्मिन् षट्त्रिंशत् तत्त्वानि निगीर्भीतानि एवं समासे कृते सति तस्याः तस्मात् महाविभूतिरूप प्रपंचात्मना व्यतिरिक्त कश्चित् अस्ति यदि केषाञ्चित् मतम् एवं विधा स्यात् चेत् तेषां वादः अनुपपन्ना। स्पष्टम्? स्पष्टं स्पष्टं स्वामीचरण। तो तदुक्तम् अस्यैव सिद्धान्तस्य उपोद्बलकत्वेन ईश्वरप्रतिविज्ञाकारिका उदाह्रियते। स्वभावमवभासस् तथा पूर्णविरण्यथा प्रकाशोऽर्थोपरोक्तोऽपि स्फटिकादिजडोपमः। स्फटिकादिजडोपमः उपरक्तर्थोऽपि प्रकाशः अवभासस्य विमर्शः अन्यथा विदु अन्यथा नास्ति एक एव प्रकाशो अर्थ उपरक्तः अपि स्फटिकादिजडोपमः प्रकाशः विमर्शं विना अन्यथा भविष्यति एवम् अस्य सरलोऽयम् अर्थः। अच्छा जस्य ये पठ्यताम् अर्थरत्नावलीकारः न कश्चित् परः अस्मात् परं किमपि नास्ति व्यतिरिक्तः कश्चित् नास्ति न कश्चित् पर इत्यादेरयं भावः तदेवं उपरिष्टात् कवलीकृत इत्यादि। तो कवलीकारः अत्र किम्? कवलीकारः भवति कवलीकृत निःशेष इत्यादि अशुद्ध शुद्ध अशुद्ध अशुद्ध शुद्धाशुद्ध शुद्धात्मना त्रिविधतत्वानि वाच्यभूतानि तस्य वाचकत्वाभेदेन त्रिवित्कृतोत् वर्णक्रमः अस्य आगमिकानां त्रिवित्करणम् एवं विधा भवति। वर्णक्रमे अशुद्ध शुद्धाशुद्ध और शुद्धात्मना तत्वानां तत्वानि त्रिविधतत्वानि वाच्यभूतानि। केषाञ्चित् मते ये सकलाः भवन्ति सकलपर्यन्ताः भवन्ति अशुद्धाः और ये मध्यवर्तिनः भवन्ति शुद्धाः शुद्धाः और विद्याम् आरभ्य शुद्ध विद्याम् आरभ्य शिवपर्यन्तं शुद्धा शुद्धात्मा शुद्धत्वाः शुद्धानि तत्त्वानि वा एवं त्रिविधतत्त्वानि वाच्यभूतानि तस्य तेषां वाच्यानां वाचकेभ्यः अभेदः अभेदे सति वर्णक्रमः त्रिवित्कृतः त्रिप्रकारः विद्यते सा मातृका तथा उच्यते। तथात्वमपि प्रकाशात्मनः तत्त्वसमूहस्य विमर्शात्मना वाचकत्वेन सदा अविभागात् प्रकाशात्मनः तत्त्वस्य प्रकाशविमर्शयोः अविनाभाव विपेक्षया प्रकाशात्वा विमर्शध्वना पृथक् नास्ति। एवमेव प्रकाशात्मनः तत्त्वसमूहस्य विमर्शात्मना प्रकाशः भवति अर्थः विमर्शः भवति शब्दः शब्दार्थयोः वाच्यवाचकयोः अभिधानाविधेययोः ऐक्यात् वाचकत्वेन सदा अविभागः मन्यते। तस्याम् एवं विकासभावम् आगतायाः परतरम् अन्यत् किमपि न विद्यते इत्यस्य श्लोकस्य आशयः। विमर्शात्मना वाचकत्वेन सदा विभागात् तस्यां परिणतायां विकासभावम् आगतायां कोऽर्थः परमप्रकाशरूपाया चिदशक्तिः सा एव वाच्यवाचकभेदेन वर्णतत्त्वरूपेण विभक्ता। तत्र कथं विभक्ता? यथा बीजाङ्कुरन्यायः भवति पश्यन्त्यां द्विदलीकृता मध्यमायां मुकुलिता वैखर्यां विकसीकृता। एवं शब्दार्थयोः किञ्चित् शब्दार्थयोः ईषत् पार्थक्यदशा भवति पश्यन्ति। तत्र मयूराण्डरसन्यायेन शिम्बिकारसन्यायेन मध्यमायां भवति शिम्बिका फलन्यायेन
शिबी शिबी फलन्यायेन और एवं वैखर्यां विकसित परायां तु शब्दार्थवाच्यवाचकयोः अविनाभाव तत्र सामरस्यमेव तावत् वर्तते। तो सा एव अस्य अर्थः किं परमप्रकाशरूपा या चित्शक्तिः सा एव वाच्यवाचकभेदेन वर्णतत्त्वभेदेन विभक्ता संकुचिता एव कुलाभिमानिनी संकुचिता एव कुलाभिमानिनी स्थिता। अत्र विभक्ता इति स्थाने एकस्मिन् कस्मिंश्चित् अलङ्कार सर्वस्व नामधेय ग्रन्थः वर्तते रामचन्द्रमहाभागः। एवम् आचार्य। तस्य मङ्गलाचरणे ग्रन्थकृता पश्यन्ति परावाक् एव पश्यन्ति मध्यमा वैखरी इति रूपेण विवर्तते। तत्र विवर्तः कीदृशः अतत्त्वतो अन्यथा तत्त्वतो अन्यथा अतत्त्वतो अन्यथा परिणामः। पश्यन्त्यादिदशामापन्नः मध्यमादशामापन्नः वैखरी दशामापन्नः परावाग् यथावत् वर्तते। परावाची विकृतिः नैव। किन्तु अत्र विभागः वर्णतत्त्वरूपेण विभागः अपि संकुचितः। वर्णतत्त्वविभागेन तत्र पश्यन्त्याम् एव वर्णतत्त्वविभागादीनि अवस्थितानि सन्ति और वर्णतत्त्वविभागेन परायाः एव यद्वा प्रकाशस्य एव चित्शक्ति अविनाभूतस्य प्रकाशस्य एव संकोचः कुलाभिमानी स्थिता सैव पुनर्वर्णतत्त्व षड्भेद संभेदनद्वारेण षडतत्त्वभेद संभेदनद्वारेण षडत्वं प्रविलापयन्ति। पुनः नाम प्रसर विसरदशाय प्रविलापयन्ति नामगुणरूपजातिलक्षणातीत परप्रकाश परमप्रकाश भूमिकाम् आढौकते स्पृशति। अत्र अत्र ढुगि इति धातु स्पर्शार्थः वर्तते गत्यर्थं वा रामसवाई महाभागा चक्रिण्ढौकस् नाम रूप जाति क्रिया लक्षणातीता परम प्रकाश भूमिका माढौकते यदा तदा विकास दशां गता परिणता भवति इति भावः। अत्र परिणामः विशिष्टः परिणामः अत्र स्फुरता एव तावत् परिणामः तत्र किं भवति परिणामः अत्र अतत्त्वतो अन्यथा परिणाम एव स्वीक्रियते। तदुक्तं संकेतपद्धत्यां संकोचः परमा शक्तिर्विकासः परमः शिव। तो विसर्गदशायां प्रायशः जनेभ्यः ये अस्य अर्थः भवतां मते किं भवति? पूषन् एकर्षे यमसूर्य प्राजापत्य व्यूहरश्मीन् समूह तेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौ आदित्ये पुरुषस्सोऽहमस्मि। अस्य व्यूहरश्मीन् पूर्वकम् ऊहरश्मीन् और संपूर्वकम् ऊह इत्यनयोरर्थः कथं क्रियते? रामसराय जी सन्ति किम्? रामसलाई महाभागा स्वामिचरणः गुरवः क्वचित् व्यापृताः सन्ति। अच्छा केवलं लॉगिन कृत्वा क्वचित् प्रस्थितः मार्गे मार्गे स्वामिचरणः ततः मार्गे नेटवर्क इत्यस्य काचित् समस्या एभ्यः कदाचित् एभ्यः ज्ञातं स्यात् शर्मा महाभागेन व्यूह समूह इत्यनयोः को अर्थः अस्मिन् प्रसंगे अस्माकं भाष्यकाराणां मते व्यूह तु संवरः समूह इत्यपि संवरः। यतोहि प्रकाशेन आच्छन्नः भगवान् सूर्यः सूर्यस्य प्रकाशेन प्रवेगितः भगवान् भगवतः पारमार्थिकं रूपं द्रष्टुं दुःशक्यम्। अतः पात्रेण सप्तस्यापि हितं मुखं तत्त्वं पूषन् अपावृणु सत्यधर्माय। अपावृणु तत्र अपावृणुः इति पदं द्वितीये मन्त्रे व्यूह समूह इति पदयोः अर्थ निर्धारणाय साहाय्यम्। एवम् आचार्य संकोची कृत्य अत्यन्तकम् अधिकस्य प्रकाशस्य तत्र समवधानदशायां स्वरूपस्य दर्शनं न भवति। राघवाचार्य भाष्ये लिखितं प्रसारय तो व्यूह अर्थात प्रसारय तद् भवति किम्?
तत्र मन्ये तत्र आदिनि तात्पर्यं भवतां यत् तत्र तात्पर्यं तत्रैव सङ्गतिः प्रतिभाति आचार्य। अत्याधिक्यदशायां चक्षुषां तत्र निमीलनं भवति यथा, तथैव अस्माकं बुद्धिः अत्यन्तप्रकाशदशायां भवत्स्वरूपदर्शने समर्था न भविष्यति। अतः मधुररूपेणैव प्रकाशं करोतु इत्यर्थः। जी ओम्। यदि भूय एव सम्प्रसार्यते भूय एव तस्याच्छादनं स्यात् भूय एव पारमार्थिकस्य स्वरूपस्य भूय एव संगोपनं स्यात् यदि अस्माकम् आचार्यदिशा यदि संह्रियते प्रकाशः तेजः संह्रियते तो तर्हि एव यत्ते रूपं कल्याणतमं रूपं तर्हि एव दृष्टिपथं यद्वा स्वात्माभेदेन अभ्युपगन्तुं शक्यते तद्वत् इहापि प्रसरः संकोचः मन्यते प्रसरः भवति संकोचः यतो हि स्वमहिम्नि अवस्थिताः पूर्ण स्वप्रकाशात्मनः परमेश्वरस्य किञ्चित् इदन्तास्पर्शेन चैत्यसम्पर्केन तस्मिन् किञ्चित् संकोचः आयाति किन्तु अत्र संकोचः शक्तेरेव भवति शिवस्य न हि इति अत्र किमपि विशिष्टं लिख्यते अररत्नावलीकारेण शिवस्य स्वरूपेण सर्वदैव स्थीयमानत्वात् सङ्कोचासक्तौ एव स्वीकार्यात्। संकोचः परमा शक्तिः विकासः परमः शिव तथ्यवाचात् तत्र अन्योन्य तत्र संकोचः सृक्षोन्मेषापन्नः शक्तिः भवति संकोचः और सा एव शक्तिः इदानीं शिवा विना भावभूता स स्वमहिम्नि अवस्थिता स्वप्रकाशात्मना स्वसंविदाकारतया अवस्थिता तद्भवति विकासः शिवदृष्टौ अपि किं नाम तत्र कुत्सितं वर्तते निस्तरङ्गः यदानीं भवति तदानीम् अकुत्सितः यदानीं सशिक्षोन्मेषेण किञ्चित् बहिर्मुखदशामापन्नः यद् अत्र बहिर्मुखता भवति शब्दार्थयोः पार्थक्यं तत् भवति संकोचः शक्तिः और विकासः परमः शिवः प्रसरदशायां शक्तिः संकोचापन्ना और विसरदशायां परमः शिवः विकासः ये प्रायशः स्थूलेक्षिकया जनेभ्यः विपरीतं भाव्यते सत्यमाचार्य सत्यम्। न कश्चित् पर इत्यादेरयं भावः तो अस्मात् एवं विधात् कथञ्चित् तत्त्वगृहीतायाः शक्तेः परतरं मन्यत् किमपि नास्ति इति प्रतिज्ञातम् और यद् प्रतिज्ञातं यत् ये केचन ये मतान्तरेषु यत् तत् व्यतिरिक्तम् अपि किमपि भवति इति येषां मतं तन्नोपपन्नम् इति अर्थरत्न इति ऋजुविमर्शनीकारः अत्र उच्यते तदेवं लक्षणविमर्शशक्त्यात्मक एव परमेश्वरो न कदाचित् अपि शक्तिरूपं व्यभिचरति उभयो अविनाभावात् यदि व्यभिचरति इति उच्यते तर्हि न स परमेश्वरः जडत्वापातात् तस्मात् शक्त्यात्मक एव परमेश्वरो नान्यः इति सिद्धं तदुक्तं शक्तयोस्य जगत्कृष्णं शक्तिमांस्तु महेश्वरः अन्यच्च शक्तिश्च शक्तिमद्रूपाद् व्यतिरेकं न वाञ्छति ये बोधपञ्चाशिकायां वर्तते केषाञ्चित् दुरूहस्थलानाम् एव विचारः करिष्यामः शिवं मणि नो चेत् अस्य ग्रन्थस्य परम्परां कदाचित् अपि नयिष्यामः पठ्यतां शक्तिश्च शक्तिमद्रूपात् शक्तिश्च शक्तिमद्रूपात् व्यतिरेकं न वाञ्छति तादात्म्यमनयोर्नित्यं वह्निदाहिकयोरिव शोनो इति स्पष्टैव जी वह्निदाहकयो वह्ने दाहिका शक्तिः यथा तद्व्यतिरिक्ता न भवति एवमेव शक्तिः शक्तिरूपात् व्यतिरेकं न वाञ्छति अत्र अस्मिन् प्रसङ्गे प्रकाशरूपस्य परमेश्वरस्य शक्तिः प्रकाशात् पृथक् किमपि नास्ति
अयम विमर्शक शक्त्यात्मक एव परमेश्वरो न कदाचित अभी परमार्थ पदार्थात्मताम व्यभिचरति। फलभेदारोपित भेदः पदार्थात्मा शक्ति ही इति प्रसिद्धः। फलभेद आरोपित भेदः पदार्थात्मा, फलभेदारोपित भेदः पदार्थात्मा शक्ति ही, ये न्यायशास्त्रे प्रसिद्धं वा। परमेश्वर एव कदाचित अपि परमार्थतां न व्यभिचरति। सदैव पदार्थात्मा शक्ति रूपेण परमेश्वर एव सदैव अवस्थितः भवति इति अस्य तात्पर्यम्। यस्याः व्यभिचरति वैशेषिकैः शक्तेः पदार्थान्तरत्वं न अङ्गीक्रियते कारणतायामेव सन्निविष्टा काचित् कारणता रूपैव शक्तिः अतिरिक्तत्वं नास्ति इत्येव तात्पर्यम्। यदि यदि व्यभिचरति, यदि परमेश्वरः शक्तिः शक्ति एव परमेश्वरः, यदि पदार्थात्मना शक्तिः व्यभिचरति तो तस्य निस्सारो व्यभिचरति निस्सारो न परमेश्वरः। यदि व्यभिचरेत तो परमेश्वरः निस्सारः भविष्यति। निस्सारमेतदखिलं ददृदे यदि स्यात्। भौमौ निवृत्तिरुदिता पयसि प्रतिष्ठा विद्यानले मरुति शांतिरतीत शांति तासां विदूरधर्मं बोधन्ते एक अपरा वर्तते। निस्सारमेतदखिलं त्वदृते यदि स्यात्। यद्वाति वायुरनलो धरणीं च धत्ते यद्वाति वायुरनलो यदहिरधरणीं च धत्ते तत्सर्वं मम तव केवलमाज्ञेयपि अपरा वर्तते। निस्सारमेतदखिलं त्वदृते यदि स्यात्। तो एवं अपि परमेश्वरः अपि त्वदृते निस्सार एव स्यात्। तो यदि निस्सार तर्हि परमेश्वरः नास्ति। चंद्रिकां विना चंद्रस्य का स्थितिः आचार्य? परमेश्वरः एव न स्यात्। निस्सारः निस्सारभूतः परमेश्वरः एव न स्यात् जडत्वापातात्। तस्मात् शक्त्यात्मक एव परमेश्वरो नान्यः इति प्रसिद्धः। वेभ्यः अन्येपि दृढशास्त्रिणः अपि पृथक् कमपि परमेश्वरं न इच्छन्ति। तं स्वशक्तिचक्रविभव प्रभवं शङ्करं नमः। स्वशक्तिचक्रविभव प्रभवं शङ्करं नमः। स्वशक्तिचक्रविभव व्यतिरेकिणं तत् महिम्नस्तोत्रे तु वर्तते। श्लोकः किं वर्तते? शिवं मणिजी किं स्वामी चरणः? यमनिरत देहार्थ घटनात् अवैति त्वां मद्धावत वरद मुक्ता युवतय युवतयः। तत्र शक्तिः ईषदपकृष्टा प्रतिपादिता। यमनिरत देहार्थ घटनात् अवैति त्वां मद्धावत वरद मुक्ता युवतयः। जी ये तत्र स्तुत्यर्थम् एव तावत्। तत्र स्तुत्यर्थं यदा अन्यत्र शक्तिस्तोत्रादौ शिवः क्वचित् किञ्चित् अवरः प्रतिपादितः, किन्तु एभ्यः स्वशक्तिचक्र प्रभव एव शङ्करः अभिवन्द्यते। शक्तयो से जडद कृष्णं शक्तिमांस्तु महेश्वरः। तो शक्तिमतो अभेदात् ये एवं मतं न स्वीकुर्वन्ति तेषामेव मतं प्रत्युत उपपन्नं नास्ति इति पंचमस्य जातः। अग्रे पठ्यतं परो हि शक्तिरहितः शक्तः परो हि शक्तिरहितः शक्तः कर्तुं न किंचन इति शक्त्या अर्थः युक्तः। शिवो नान्य इति प्रतिज्ञातं परमेश्वरेण। इदानीं हेतुपन्यासेन तमं पठ्यताम्। उभयोः पौर्वापर्यसङ्गतिः वर्तते। किं स्वामी चरणः? उभयोः श्लोकयोः परो हि शक्तिरहितः शक्तः कर्तुं न किंचन शक्तस्तु परमेशानि शक्त्या युक्तो यदा भवेत्। अग्रिमं पठ्य शक्त्या विना शिवे सूक्ष्म विना शिवे धामन विद्यते ज्ञाते न किमहे सामने कर्म कर्म न जी
इदानीं हेतुपन्यासेन त्वमर्थं समर्थयति। परः परमेश्वरः शक्तिरहितः शक्त्या रहितश्चेत् किञ्चन स्वल्पमपि कर्तुं न शक्तः असक्तत्वादिति यावत्। अर्थः शक्तिशक्तिमतोर्भेदाद्। विन्यासः पश्चात् भविष्यति यादव ऋजुविमर्शिनी पठ्यते। अस्तु स्वामीजि। शक्तिरहितः परो अस्ति इत्यस्मिन् पक्षे दूषणं माह परो हि इति। इतः परः परमेशः वीर्हेतौ शक्तिरहितः शक्त्या वैभवेन रहितः शक्तः कर्तुं न किञ्चन इत्यस्य अयम् अर्थः। सृष्ट्यादिषु कर्मसु मध्ये न किञ्चिदपि कर्म सम्पादयितुं शक्नोति असमर्थत्वात् इति। शक्तिवैधुर्यपक्षे अत्र सृष्ट्यादिषु पञ्चकृत्येषु सृष्ट्यादि इति पञ्चविकानाम् एव उपलक्ष्यते। जी स्वामीचरण। शक्तिवैधुर्यपक्षे तु कर्तृताम् उक्त्वा शक्तिमत्पक्षे कर्तृताम् आह शक्तिस्तु इति। अकर्तृता एवं विच्छेदः भवति। शक्तिवैधुर्यपक्षे तु अकर्तृताम् उक्त्वा अकर्तृताम् उक्त्वा शक्तिमत्पक्षे कर्तृताम् आह कर्तृताम् उक्त्वा शक्तिस्तु इति। शक्त्या विमर्शाख्यया स्वाभाविक्या संविदा युक्तः सम्मिलितः समर्षीभूतः इत्यर्थः। यदुक्तं शक्तोश्च जगत्कृष्णं शक्तिमास्तु महेश्वरः इति। पंचदशिकायामपि शक्तिश्च शक्तिमद्रूपं व्यतिरेकं न वाञ्छति तादात्म्यमनयोर्नित्यं बह्निदाहकयोरिव। शिवसूत्रेऽपि शिवसूत्रेऽपि सुशक्तिप्रचयो विश्वम् इति। श्रीविज्ञानभैरवेऽपि शक्तिशक्तिमतोर्यस्माद्दभेदः सर्वदा स्थितः अतस्तद्धर्मधर्मित्वात् पराशक्तिपरात्मनः न बह्नेर्दाहिका शक्तिर्व्यतिरिक्ता विभाव्यते इति। इति च चकारः इति च शक्तिमत्परमेश्वर व्यतिरिक्त पक्षे शिवादीनाम् अभिधानाभिधेयसिद्धिश्च न संभवति इत्याह शक्तिति। शक्त्या विना शक्ति सम्मिलित व्यतिरेक पक्षे शिवे परमश्रेयोरूपिणी सूक्ष्मे अतिक्रांत चक्षुरादि संविद देवी प्रसर मार्गे नाम शिव महेश महेश्वर शंकर परमेश्वर महादेव मृड महेशानेशाद्यभिधान व्यवहार इत्यर्थः। नाम धाम न विद्यते यद नाम धाम न विद्यते शक्त्या विना शिवे सूक्ष्मे नाम धाम न विद्यते। नाम धाम न विद्यते शक्तिं शंभुं क एव बुबुधे गिरिराजकन् पूर्वं करग्रहण मंगलतो भवत्या शंभुं क एव विबुधे गिरिराजकन्। एक श्लोकः तन्मूलं तव जननी ताटङ्कमहिम तव जननी ताटेन एतत्तु विपद्यन्ते विश्वे इति पृथक् प्रसङ्गः। जी अत्र शक्ति शिवे सूक्ष्मे नाम धाम शक्त्या विना शिवे सूक्ष्मे नाम धाम न विद्यते। नाम न विद्यते शिवस्य शिवसहस्रनामसु एकोऽपि नाम यदि विमर्श रूपिणी शक्ति अकजटतवेशादि मातृकाक्षराकार न स्यात् चेत् तो सहस्रनाम शिवस्य सहस्रनाम रुद्र्यां वा नम मन्यव इखवे नमः ये नमः किं हिरण्यबाहु किं सेनानां पतये सेनानाम् अधिपतये पतये नमः। तो शतरुद्री इत्यादिषु रुद्राणाम् अभिधानम् एव नाम एव कश्चित् न अज्ञास्यत् यत् तर्हि एव ज्ञायते यदि वर्णात्मिका शक्त्या शिवा विना भावभूतायाः शिवः संपृक्तः तत्र नामधाम न विद्यते इत्यस्य प्रसंगे अनेन शक्त्या विना सम्मिलित व्यतिरेक पक्षे शिवे परमश्रेयो रूपिणी शिवे अतिक्रांत चक्षुरादि संविद देवी प्रसर मार्गे हाँ जी ये अंतःकरण द्वारा चैतन्यात्मिका चित्त शक्ति रेव अंतःकरणावच्छिन्ना सन् चक्षुरादि द्वारेण बहिर्निर्गत्य घटादीन पदार्थान् व्याप्नोति और तेन ऐक्यं विभाव्य घटादि अज्ञानाकारणम् आवरणं भङ्क्त्वा झटिति सौरालोकादिवत् झटिति संकोच विकासमापन्ना तत्र घटादिभ्यः ऐक्यं प्राप्य तदानीं भवति प्रमा अयं घटः। कथं जी तो
अतिक्रांत चक्षुरादि देवी संविद देवी प्रसन्ना तद्वत् शिवस्तु न भवति, वह एवं न भवति। ये तो अतीव मंदानां कृते यंत्र विग्रह मणि इत्यादिषु देवता बुद्धिर्भवति, किंतु वस्तुतः शिवः यदानीं शक्त्या सम्मिलितः संपृक्तः तदानीमेव शिवः नामधामवान् भवति। शिव महेश महेश्वर शंकर परमेश्वर महादेव मृड महेश इत्यादि व्यवहारः शक्तिमतः शिवस्य एव सिद्ध्यन्ते। जी स्वामी जी। शक्ति विरहितस्य शक्ति विधुरस्य शिवस्य नाम भवितुं न शक्नोति, तद्वत् धाम अपि न भवति। जी स्वामी स्वभाव हाँ जी तत् एकेन लिखितं भिक्षाटनं च नटनं च परेत भूमौ अज्ञातसम्भवमना कलितान्ववायं भिक्षासनं च कलितान्ववायं किं वर्तते अज्ञातसम्भवमना कलितान्ववायं भिक्षुं कपालिनमवाससमद्वितीयं पूर्वं करग्रहणमङ्गलतो भवत्याः शम्भुं क एव बुबुधे गिरिराजकन्। तो शिवे सूक्ष्मे नाम धाम न विद्यते, शंभुम क एव बुभते, केनापि कः शंभुः को निवसति तत् इति केनापि ज्ञातं न आसीत्। स्वामी चरणः किम् अस्ति तत् पुनः लिखितुम् इच्छामि स्वामी। लिख्यते भिक्षुं कपालिनम् अवाससं भिक्षुं कपालिनम् अवाससमद्वितीयम् भिक्षुं कपालिनम् कपालिनम् अवाससम् अवाससम् अद्वितीयम्। द्वितीयम्। अज्ञात संभव ये अपरः वर्तते आशयः तु तस्या अस्यापि श्लोकस्य आशये भिक्षुं कपालिनमवास समद्वितीयम् अज्ञात संभव मना कलितान्ववायम् अज्ञात संभव संभवम ये पूर्वार्धः वर्तते अज्ञात संभव मना कलितान्ववायम् भिक्षुं कपालिन लिख्यते अज्ञात संभव मना कलिता अन्ववायम् कलितान्ववायम् भिक्षुं अज्ञात संभव मना कलितान्ववायं भिक्षुं कपालिनमवास समद्वितीयम् भिक्षुं भिक्षुं कपालिनमवास अवाससम् अद्वितीय अवाससमद्वितीयम् अवाससम् द्वितीयम् पूर्वं करग्रहणमङ्गलतो पूर्वं करग्रहण मङ्गलतो भवत्या मङ्गलतो भवत्या शम्भुं क एव बुबुधे शम्भुं क एव बुबुधे शम्भुं क एव बुबुधे बुबुधे वकारः बकारः नहीं बुबुधे बुबुधे बकारः जी बुबुधे न गिरिराज कन्ये गिरिराज कन्या कन्ये कन्या संबुध्यन्तम्। जी अत्र उक्तं परो हि शक्तिरहितः शक्तः कर्तुं न किंचन शक्तस्तु परमेशानि शक्त्या युक्तो यदा भवेत् शक्त्या विना शिवे सूक्ष्मे नाम धाम न विद्यते ज्ञातेनापि महेशानि शर्म कर्म न किंचन। न किंचन न तो यदि कदाचित् ज्ञानमपि स्यात् तो तस्य शर्म कर्म तस्य यद् पंचकृत्य अनुग्राहादि कर्मसु समर्थः शिवः न स्यात् न सिद्ध्यति। अच्छा अपरः ध्यानावष्टम्भकाले तु नरतिर्नवनस्थितिः। स्वामी चरणः तत्र सप्तसत्यां यत् सा वैष्णवी शक्तिरनन्तवीर्या इत्यादिकं लिखितं वर्तते तस्य संगतिः कथं भविष्यति स्वामी चरणः? सा वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। अत्र मोक्षः मोक्षहेतुः कथं स्यात्?
तो तत्कृते मोक्षः किं भवति इति आदौ पर्यालोचनीयम्। बन्धनः बन्धः कुतस्मादागतः? आविद्यकं। बन्धः सदैव आविद्यकं भवति। अविद्यया बन्धः आगतः। बन्धस्य निवृत्तिः कथं स्यात्? विद्यया स्यात्। तो ब्रह्म विद्यात्मिका या वैष्णवी शक्तिः भगवती हम्म, सा बन्धहेतुः अपि वर्तते। तत् स्वस्वव्यापारे सर्वान् जनान् नियोजयति सृष्टेः उत्पन्नस्य सृष्टेः रक्षणार्थम्। सा एव ये एकान्ततः मुमुक्षवः अविद्या तत् कार्येषु निर्विण्णाः ब्रह्मलोकपर्यन्तेषु सुखेषु येषां महत्त्वबुद्धिर्नास्ति तस्य एकान्ततः आत्मनः साक्षात्काराय यतमानाः सा एव भगवती वैष्णवी। अत एव प्रोक्तं त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया हम्म, सम्मोहितं देवी समस्तमेतत्। सृष्टि बीज विश्वस्य बीजं सृष्टि हेतुवी और स्थितिकारिणी अपि भवती एव अनन्तवीर्या इति पदादिभ्यः। और विश्वस्य बीजं परमासि माया, परम माया भगवती ये वैष्णवी भगवती। अत्र वैष्णवी इति नाने पराम्बा एव अत्र स्तूयते। अच्छा। त्वं त्वं वै प्रसन्ना भुवि मुक्ति हेतु हो, त्वं वै प्रसन्ना सा एव आनुग्राहिकात्मिका शक्तिः सती बद्धानां भुवि मुक्ति हेतु हो। अत्र मोक्षाय आत्मसाक्षात्काराय या ब्रह्म विद्या वर्तते सा सा विद्या या विमुक्तये ब्रह्म विद्यात्मिका सती जनान् मोचयति भवसागरात् उत्तारयति भवसागरे। और एते एभ्यः अज्ञानकल्पितात् बन्धात् ज्ञानासाधनेन ज्ञानदानेन विवेकवैराग्यादि वितरणेन सा मोक्षे मोचयति एवमस्य अर्थः। अत्र संगतिः अपि एवमेव वर्तते। शक्त्या विना नावधाम न विद्यते। अनिर्मोक्ष प्रसंगः स्यात् कस्यापि बन्ध मोक्ष इति व्यवस्था एव सर्वं उच्छिन्ना स्यात् यदि केवलं स्वप्रकाशात्मशिव व्यतिरिक्ता काचित् शक्तिः एव तस्य पंचकृत्यादि हेतुभूता न स्वीक्रियेत चेत्। जी। तो अत्र प्रसंगः नित्या षोडशी कारणवे भगवती महाषोडशी एव अस्य प्रतिपाद्या वर्तते। जी। तो तस्याः एव अत्र उच्छ्रयः वर्तते। स्वशक्तिप्रचयो अस्य विश्वम् अग्रे शिवे इति महेश्वर मृड इत्यादि अविधानव्यवहारः नामधाम न विद्यते। तो येषां व्यवहारः न स्यात् पदपदार्थयोः तत्र पदपदार्थ पद पद पदार्थयोः संधायिनी शक्तिः न स्यात् चेत् तर्हि महेश महेश्वर शंकर इत्यादीनां पदानाम् अर्थानां च रथघोष और समुद्रघोष रथघोष इत्यादिवत् वैयर्थ्यं स्यात्। तदं यथा ये साधारणा प्राक् असंस्कृतानां निरक्षराणां ते शिव शिव इति यत्किमपि मुखे आयाति तम् उच्चारयन् ते अर्थतः अर्थभावना तेभ्यः न भवति, अर्थस्फुरणा न भवति। तदैव सर्वं सर्वो व्यवहारः स्यात्। अत एव शिवे सूक्ष्मे नामधाम न विद्यते। ध्यानावष्टमकाले तु नरतिर्न मनस्थितिः इत्यपि न स्यात्। नरतिर्न मनस्थितिः ध्यानावस्थन अवष्टम ध्यानेन ध्यान समये प्रविश्य परमांतर परमार्गान्तः सूक्ष्माकार स्वरूपिणी कवलीकृत निश्शेषा बीजांकुरतया स्थिता। अत्र ध्यानम् इति यतेभ्यः तत्र प्रत्ययैकतानता ध्यानं यत् पातञ्जलानां भवति तन्मन्ये अत्र आगमिकैः न स्वीक्रियते। ध्यानेन ध्यानं समाधेरप्युपलक्षणम्। अयमर्थः अशक्तशिवैत्यङ्गीकृतौ ध्यानसमाधानवेलायां महानन्दोदधिनिमग्नानां महायोगिनां विश्वात्मैक्यात्म शिवशक्ति सामरस्य महारदरमणं तत्र मनसः स्थिरीकरणं च न भवति। कथं? यदि शक्तिः न स्यात्
तर्ह्येव योगिभिश्वभूते कुण्डलिन्याः शक्तिरूपिण्याः जागरणं कृत्वा चक्रात् चक्रान्तरं नीत्वा सहस्रारे शिवेन ऐक्यं विभाव्यते। एवं शिवेन ऐक्यं प्राप्तया प्राप्तस्य शिवस्य एव नामधामादि सार्थकत्वं भवति। तो ध्यानादौ अपि कस्यापि स्मरणात् न स्यात्। तो अस्य शक्तिः मुकुरस्थानीया शक्ति यथा शिवः मुकुरे जनः कश्चित् चैत्रः मैत्रः वा मुकुरे स्वमुखस्य बिम्बं प्रतिबिम्बम् आलोक्य अहम् अमुकः अमुकः चैत्रः मैत्रे वा इति जानाति। तद्वत् सा एव विमर्शशक्तिः अन्यान् मुकुरान्तरवर्ती मुकुरे प्रतिबिम्बभूतान् भूतान् अपि शिवः बिम्बभूतः और विमर्शशक्तिः प्रतिबिम्बभूता इत्यपि ज्ञापयति। तर्ह्येव ध्यानदशायां शक्तिविच्छिन्नाः शक्त्या विना ध्याने रतिः मनस्थितिरपि न स्यात् और चित्तैकाग्र्यम् अपि न स्यात् और तत्र रतिः अपि न स्यात्। अपरं किमासीत् ध्यानावष्टम्भकाले तु न रतिर्न मनस्थितिः। अस्य पञ्चमः षष्ठः सप्तमः अष्टमः श्लोकः एवमेव एतेषां पौर्वापर्यसङ्गतिः वर्तते। जी स्वामी जी। शक्त्या विना इत्यस्य सर्वत्र अध्याहारः क्रियते। जी शक्त्या विना ज्ञातेनापि शर्म कर्म न विद्यते। ध्यानावष्टमकाले तस्मिन् शिवे रतिर्न भविष्यति, मनसा स्थितिर्न भविष्यति। और किं भूयः प्रविश्य परमार्गान्तः सूक्ष्माकार स्वरूपिणी कवलीकृत निःशेषा बीजाङ्कुरतया स्थिता शक्तिर्भवति और तया शक्त्या एव वामा शिखा ज्येष्ठा सिंगाटका कारताङ्गतया शक्त्या एव शिवस्य शिवत्वं सिद्ध्यति अन्यथा न। अस्य पठ्यतां वर्तर ये ऋजुविमर्शिनी पठ्यताम्। इदानीं शक्त्या रहितः शिव इत्यस्य बहुदोषदुष्टत्वं दर्शयति। शक्त्या विना इत्यादिना शक्त्या विना शिवे सूक्ष्मे नाम धाम न विद्यते इति। शक्त्या विना शक्तिरहिते विमर्शरहिते शिवे सूक्ष्मे दुर्विज्ञेये नाम धाम न विद्यते। नाम ईश्वरः शिव इत्यादि, धाम प्रकाशो ज्ञानम्। कोऽर्थः शक्तिरहितः शिव इत्यस्मिन् पक्षे शिव ईश्वर इत्यादिनामभिर्निर्देशो भवेत्। अनिर्देशो इति नामभिर् अनिर्देशो तथा शक्तिरहितः शिव यदि इत्यस्मिन् शिक्तः पदस्य अर्थस्य अर्थेन पदार्थयोः सन्धायिनी शक्तिः न स्यात् चेत् तो शिवसहस्रनामसु एकस्यापि नामस्य कश्चित् अर्थः न स्यात्। शिवस्य प्रतिपादकत्वम् एव कस्यचित् नाम्नः न भविष्यति इत्यस्य आशयः। तस्मात् उभयदोषं परिहर्तुमिच्छता। महाविमर्शपरः शक्त्यात्मकः परमशक्त्या विना इत्यादि। अधुना शक्तिराहित्ये सत्यस्य बहुदोषदुष्टत्वं दर्शयति शक्त्या विना। तदेव अस्ति न? एवं धाम नाम व्याख्यातम्। धाम स्थान प्रकाशानुभवोन्मेष उद्योत उद्योत उद्यन्त्रिता। स्थान उद्यन्त्रिता प्रकाशानुभवोन्मेष उद्यन्त्रिता इत्यादि सिद्धिः भवति धामः। अर्थात क्व वर्तते धाम नाम तस्य मुखस्य धाम क्व वर्तते इत्येव धाम प्रकाश अनुभव उन्मेषस्य उद्यन्त्रिता सिद्धिः अपि शक्तिविदुरस्य शिवस्य न सिद्ध्येत। परिस्फुरत्ता नाम शाक्तं तेज इति यावत्। एवञ्च एवमयम् इत्येवं रूपेण कश्चित् वस्तुविशेषो ज्ञातो भवति स तु अस्य स्वभावः स तद्विशिष्टः सदा भवति सैव शक्तिरिति वयं मन्यामहे तदभावे तस्य ज्ञातत्वं न सम्भवति। ये सम्भुंक एव बुबुधे गिरिजाजकन्य तत्तिष्ठन् ज्ञात ज्ञातपक्षेऽपि शिवस्य प्रयोजनाभावं दर्शयति। यदि कथञ्चित् जानीयात् अपि शक्तिविधुरं शिवम् अपि यदा कथञ्चित् जानीयात् तो ज्ञातेन कर्मीभूतेन अर्थसामर्थ्यात् महेशानी इति आमन्त्रणं शक्तिव्याप्तिपरामर्शसूचकम् अशक्तः शिवः इति तद् पक्षोपन्यासोऽपि तद्विकासोपन्यासेन तात्पर्यं शर्म नाम
शिवशक्तिसामरस्यात्म परिपूर्ण अहम परामर्शस्थितिलक्षणम् अकृत्रिमं सुखम भवति शर्म। ये शर्म च मे वर्म च मे अंगानि च मे स्थीनि च मे अत्र शर्म नाम सुखम। जी, सुखम को भवति शिवयोः सामरस्यम् एव शिवम शंकर एव सुखात्मकः। शम सर्वानर्थनिवृत्तिः परमानंद प्राप्तिः तं करोति इति शंकरः। जी, परिपूर्ण हंता परामर्श स्थिति लक्षणम अकृत्रिमं सुखम भवति शर्म। कर्म, ये शर्म कर्म न शर्म न कर्म च शर्म च आभासन रक्ति विमर्शन बीजावस्थापन तद विलापनानि तानि पंचकृत्यानि तथापि तद्वद पंचकृत्यानि करोति। पंचकृत्यानि कानि? आभासन एकः, रक्तिः द्वितीयः, विमर्शनः तृतीयः, बीजावस्थापनं चतुर्थः और प्रविलापनम् प्रविलापन एवं पंचकृत्यानि करोति। तो तत्र कर्म अपि न विद्यते। शक्त्या विना चित् शक्तिं विना ये प्रतिविज्ञाहृदयस्य सूत्रं वर्तते। प्रतिविज्ञाहृदयस्य तो तत् तस्य बीजावस्थापन ये रति आभासन रक्ति विमर्शन बीजावस्थापन प्रविलापन विलापनतस्थानि तद् विलापनतस्थानि पंचकृत्यानि अपि न सिद्ध्येत शक्तिं विना। ध्यानेति ध्यानं समाधेरप्युपलक्षणम् अशक्तः शिव इत्यङ्गीकृतौ ध्यान समाध बेला समाधान बेलायां महानंदो दधिनिमग्नानां महायोगिनां ये महा आनंदोदधि इत्यस्मिन् योगिनः कथं निमग्ना हृदयैव निमज्जामृतमये ददत्यन्त्यस्तत्त्वं किमपि यमिनस्तत् किल भवान्। मनप्रत्यग्चित्ते किं सम्पूर्णं पठ्यताम्। मनप्रत्यग्चित्ते सविदमवधायात्तमरुदः प्रेरिष्यत रोमाणः प्रमदसलिलोत संगितदृशः यदा लोक्यो ह्लादा हृदय निमज्जामृतमयी। ये अमृतमये हृदय यथा योगिनः निमज्जन्ति आनंदमयी समाधान वेलायां महा आनंद उदधि निमग्नानां महायोगिनां विश्वैकात्म्य आत्मशिवशक्ति सामरस्य महाहृदरमणं तत्र मनसः स्थिरीकरणं च न भवति न भविष्यति यदि शक्ति शिवविधुरः। एतदा एव ये वेदां ये पुराणादो या कथानकं वर्तते तत्सर्वं ईदृशान् तान्त्रिकम् आगमिकरहस्यं पुरस्कृत्य एव एतेषाम् आख्यानानां रूपकानां तत्र निगुम्बनं भवति। जी जी समझ। एकः वर्तते हरिः शूलं विधेर्मुण्डं हृत्वा यदगमयदंसावरणतां। शक्तिविधुरः शिवः कीदृशः भविष्यति? विधेर्मुण्डं हृत्वा यदगमयदंसाभरणतां हरिं शूलप्रोतं विधेर्मुण्डं हृत्वा यदकुरुत पात्रं करतले हरिं शूलप्रोतं यदगमयदंसावरणताम् अलञ्चक्रे कंठं यदपि गरलेनाम्बगिरिश शिवस्थाया शक्तेः तदिदमखिलं ते विलसि। एवं कुर्वतः अपि शिवस्य किं भवति? मंगलं मांगल्यं भवति। भवतु नाम एवमखिलं तथापि स्मर्तॄणां परम वरद परमं मंगलम् शिव संपृक्तस्य शिवस्य शक्तिविधुरस्य शिवस्य भवति अनुवादः। तत्र भवति महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णोर्काम्यत् भुजपरिहरुगुणग्रहगणं मुहुर्द्यौर्दौस्थं यात्यनिवृत जटाताडित तटा जगदरक्षा ये त्वं नटजिननुवामयिव विभूत। ये भवति शिवस्य शक्ति विधुरस्य शिवस्य नामधावन विद्यते। तस्य कर्मसु कर्म शर्म न भवति और ध्यानादि प्रसंगः अपि शक्तिं विना ध्यान शक्ति कुंडलिनी चित् शक्ति इति शक्तिपात द्वारा एव ध्यानादौ सामर्थ्यं उत्पद्यते। अद्य एतावता विरमिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने।
किसान परमात्मा परमात्मा प्रणाम स्वामी जी। अपार क्या चीज़ है? देख अब देख। बंदर मामा पेन पजामा वही बात सबका है कैसे? मुझे पता। छह को तो भी ले तो बढ़िया पानी है सिर्फ पानी भी नहीं आ रहा तेरे
Bener mama apa? Sa, paano ko yun? Pan, Pilip. Buhay pa rin.